ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याम् एकादशः पाठः। एकादशः अकारान्तः पुल्लिङ्गः एकादश शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनम्। एकादशः विशेषणं, पाठः विशेष्यः। एक च दश च एकादश, एकादशानां पूरणः एकादशः। 11वां पाठ पदकुण्डव पाठमु। आकाशः आकाशः अकारान्तः पुल्लिङ्गः आकाशशब्दः प्रथमा विभक्तिः एकवचनम्। आसमन्तात् काशन्ते दीप्यन्ते सूर्यादयो यत्र स आकाशः। आकाश आकाशमु। दिवा प्रकाशते सूर्यः, दिवा अव्ययः प्रकाशते प्रपूर्वक काश्रीदीप्तौ धातुः लट् लकार प्रथमपुरुषः एकवचनं। सूर्यः अकारान्तः पुल्लिङ्गः सूर्यशब्दः प्रथमा विभक्तिः एकवचनम्। सरति गच्छति आकाशे इति सूर्यः। सूर्य दिन में प्रकाशित होता है। सूर्युडु दिनमुलो प्रकाशिस्तुन्नाडु। रात्रौ प्रकाशते चंद्रः, रात्रौ इकारान्तः स्त्रीलिङ्गः रात्रिशब्दः सप्तमी विभक्तिः एकवचनं। प्रकाशते प्रपूर्वकाश्रीदीप्तौ धातुः लट् लकार प्रथमपुरुषः एकवचनं। चन्द्रः अकारान्तः पुल्लिङ्गः चन्द्रशब्दः प्रथमा विभक्तिः एकवचनं। चन्दति दीप्यते इति चन्द्रः। चंद्र रात्रि में प्रकाशित होता है। चंद्रुडु रात्रि प्रकाशिस्तुन्नाडु। सूर्यः चंद्रः च परमेश्वरस्य द्वे नेत्रे स्तः। सूर्यः अकारान्तः पुल्लिङ्गः सूर्यशब्दः प्रथमा विभक्तिः एकवचनं। चंद्रः अकारान्तः पुल्लिङ्गः चन्द्रशब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः परमेश्वरस्य अकारान्तः पुल्लिङ्गः परमेश्वरशब्दः प्रथमा विभक्तिः एकवचनं। परमेश्वरस्य अकारान्तः पुल्लिङ्गः परमेश्वरशब्दः षष्ठी विभक्तिः एकवचनं। द्वे संख्यावाची द्विशब्दः प्रथमा विभक्तिः द्विवचनं। नेत्रे अकारान्तः नपुंसकलिङ्ग नेत्रशब्दः प्रथमा विभक्तिः द्विवचनं। स्तः असभुवि धातुः लट् लकार प्रथमपुरुषः द्विवचनम्। ईष्टे इति ईश्वरः। परमश्चासो ईश्वरश्च परमेश्वरः तस्य परमेश्वरस्य। नीयते नयति वा अनेन इति नेत्रम्। ते नेत्रे। सूर्य और चंद्र परमेश्वर के दो नेत्र हैं। सूर्युडु मरियु चंद्रुडु परमेश्वरुनि रण्डु कंड्लु। एताभ्यां नेत्राभ्यां परमेश्वरः पश्यति जनानां व्यवहारम्। एताभ्यां सर्वनाम नपुंसकलिङ्ग एतत् शब्दः तृतीया विभक्तिः द्विवचनं। नेत्राभ्याम् अकारान्तः नपुंसकलिङ्ग नेत्रशब्दः तृतीया विभक्तिः द्विवचनं। परमेश्वरः अकारान्तः पुल्लिङ्गः परमेश्वरशब्दः प्रथमा विभक्तिः एकवचनं। पश्यति दृशिर्प्रेक्षणे धातुः लट् लकार प्रथमपुरुषः एकवचनं। जनानाम् अकारान्तः पुल्लिङ्गः जनशब्दः षष्ठी विभक्तिः बहुवचनं। व्यवहारम् अकारान्तः पुल्लिङ्गः व्यवहारशब्दः द्वितीया विभक्तिः एकवचनम्। एताभ्यां विशेषणं नेत्राभ्यां विशेष्यः। इन दो नेत्रों के द्वारा परमेश्वर लोगों के व्यवहार को देखता है। ఈ రెండు కళ్ళ ద్వారా పరమేశ్వరుడు జనుల వ్యవహారాన్ని చూస్తున్నాడు. ये जनाः पुण्यम् आचरन्ति ते प्रियाः भवन्ति परमेश्वरस्य। ये सर्वनाम पुल्लिङ्ग यत् शब्दः प्रथमा विभक्तिः बहुवचनं। जनाः अकारान्तः पुल्लिङ्गः जनशब्दः प्रथमा विभक्तिः बहुवचनं। पुण्यम् अकारान्तः नपुंसकलिङ्ग पुण्यशब्दः द्वितीया विभक्तिः एकवचनं। आचरन्ति आङ् पूर्वक चरगति भक्षणयोः धातुः लट् लकार प्रथमपुरुषः बहुवचनं।
ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनं प्रियाः अकारान्तः पुल्लिङ्गः प्रियशब्दः प्रथमा विभक्तिः बहुवचनं भवन्ति भूसत्तायां धातुः लट्लकार प्रथमपुरुषः बहुवचनं परमेश्वरस्य अकारान्तः पुल्लिङ्गः परमेश्वरशब्दः षष्ठी विभक्तिः एकवचनं ये विशेषणं जनाः विशेष्यः ते विशेषणं प्रियाः विशेष्यः। जो लोग पुण्य आचरण करते हैं वे परमेश्वर के प्रिय होते हैं। ఏ జనులైతే పుణ్యాన్ని ఆచరిస్తున్నారో వారు పరమేశ్వరునికి ప్రియులు। परम ये जनाः पापम आचरन्ति ते अप्रियाः भवन्ति तस्य। परम अव्ययः ये सर्वनाम पुल्लिंग यत् शब्दः प्रथमा विभक्तिः बहुवचनं जनाः अकारान्तः पुल्लिंगः जनशब्दः प्रथमा विभक्तिः बहुवचनं पापम अकारान्तः नपुंसकलिंग पापशब्दः द्वितीया विभक्तिः एकवचनम् आचरन्ति आङ् पूर्वचरगति भक्षणयोः धातुः लट्लकार प्रथमपुरुषः बहुवचनं ते सर्वनाम पुल्लिंग तत्शब्द प्रथमा विभक्तिः बहुवचनम् अप्रियाः अकारान्तः पुल्लिंगः अप्रियशब्दः प्रथमा विभक्तिः बहुवचनं भवन्ति भूसत्तायां धातुः लट्लकार प्रथमपुरुषः बहुवचनं तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं। पाति रक्षति अस्माद् आत्मानम् इति पापम। पर जो लोग पाप करते हैं वे उसके अप्रिय होते हैं। ये सदाचारेण प्रीणयन्ति परमेश्वरं ते अनुभवन्ति सुखम। ये सर्वनाम पुल्लिंग यत् शब्दः प्रथमा विभक्तिः बहुवचनं सदाचारेण अकारान्तः पुल्लिंगः सदाचार शब्दः तृतीया विभक्तिः एकवचनं प्रीणयन्ति प्रीङ् प्रीणने धातुः लट्लकार प्रथमपुरुषः बहुवचनं परमेश्वरम् अकारान्तः पुल्लिंगः परमेश्वरशब्दः द्वितीया विभक्तिः एकवचनं ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनम् अनुभवन्ति अनुपूर्वक भूसत्तायां धातुः लट्लकार प्रथमपुरुषः बहुवचनं सुखम् अकारान्तः नपुंसकलिंग सुखशब्दः द्वितीया विभक्तिः एकवचनं। सताम आचारः सदाचारः तेन सदाचारेण। जो सदाचार से परमेश्वर को संतुष्ट करते हैं वे सुख का अनुभव करते हैं। ఎవరైతే సదాచారంతో పరమేశ్వరుణ్ణి సంతోషింపజేస్తున్నారో వాళ్ళు సుఖాన్ని అనుభవిస్తున్నారు। పరం ఏ దురాచారేణ కోపయంతి తం ते अनुभवन्ति दुःखम। परम अव्ययः ये सर्वनाम पुल्लिंग यत् शब्दः प्रथमा विभक्तिः बहुवचनं दुराचारेण अकारान्तः पुल्लिंगः दुराचार शब्दः तृतीया विभक्तिः एकवचनं कोपयन्ति कुपक्रोधे धातुः लट्लकार प्रथमपुरुषः बहुवचनं तं सर्वनाम पुल्लिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं ते सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः बहुवचनम् अनुभवन्ति अनुपूर्वक भूसत्तायां धातुः लट्लकार प्रथमपुरुषः बहुवचनं दुःखम् अकारान्तः नपुंसकलिंग दुःखशब्दः द्वितीया विभक्तिः एकवचनं। पर जो लोग दुराचार से उसको कोपित करते हैं वे दुख का अनुभव करते हैं। కానీ ఎవరైతే దురాచారంతో అతన్ని కోపిస్తున్నారో వాళ్ళు దుఃఖాన్ని అనుభవిస్తున్నారు। प्रथमः कुमारः प्रथमः अकारान्तः पुल्लिंगः प्रथमशब्दः प्रथमा विभक्तिः एकवचनं कुमारः अकारान्तः पुल्लिंगः कुमारशब्दः प्रथमा विभक्तिः एकवचनं प्रथमः विशेषणं कुमारः विशेष्यः। पहला कुमार मोदटी कुमारुडु। कुत्र प्रकाशते सूर्यः कुत्र अव्ययः प्रकाशते प्रपूर्वकाश्रिदीप्तो धातुः लट्लकार प्रथमपुरुषः एकवचनं सूर्यः अकारान्तः पुल्लिंगः सूर्यशब्दः प्रथमा विभक्तिः एकवचनं।
సూర్య కహా ప్రకాశిత్ హోతా హై? సూర్యుడు ఎక్కడ ప్రకాశిస్తున్నాడు? ద్వితీయః కుమారः ఆకాశే. द्वितीयः अकारान्तः पुल्लिङ्गः द्वितीयशब्दः प्रथमाविभक्तिः एकवचनं कुमारः अकारान्तः पुल्लिङ्गः कुमारशब्दः प्रथमाविभक्तिः एकवचनं द्वितीयः विशेषणं कुमारः विशेष्यः. दूसरा कुमार आकाश में आकाशंलो. प्रथमः कुमारः कुत्र वा प्रकाशते चन्द्रः? कुत्र अव्ययः वा अव्ययः प्रकाशते. प्रपूर्वकाश्रीदीप्तौ धातुः लट्लकार प्रथमपुरुषः एकवचनं चन्द्रः अकारान्तः पुल्लिङ्गः चन्द्रशब्दः प्रथमाविभक्तिः एकवचनं. चंद्र कहाँ प्रकाशित होता है? चंद्रुडु एक्कड प्रकाशिस्तुन्नाडु? द्वितीयः कुमारः आकाशे एव. आकाशे अकारान्तः पुल्लिङ्गः आकाशशब्दः सप्तमी विभक्तिः एकवचनं एव अव्ययः. आकाश में ही आकाशं लोने. अपि नाम अस्ति किंचित् अन्यद् आकाशे. अपि अव्ययः नाम नकारान्तः नपुंसकलिङ्ग नामन शब्दः प्रथमाविभक्तिः एकवचनं अस्ति. असभुवि धातुः लट्लकार प्रथमपुरुषः एकवचनं किंचित् अव्ययः अन्यद् सर्वनाम नपुंसकलिङ्ग अन्यत् शब्दः प्रथमाविभक्तिः एकवचनं आकाशे अकारान्तः पुल्लिङ्गः आकाशशब्दः सप्तमी विभक्तिः एकवचनं. क्या आकाश में दूसरा कुछ है? ఆకాశంలో ఇంకేదైనా ఉన్నదా? प्रथमः कुमारः अस्ति एव अस्ति असभुवि धातुः लट्लकार प्रथमपुरुषः एकवचनं एव अव्ययः. हे हि उन्नति. किं तद्? किं सर्वनाम नपुंसकलिङ्ग किं शब्दः प्रथमाविभक्तिः एकवचनं तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः प्रथमाविभक्तिः एकवचनं. वह क्या? अदेमिति. कृपया कथय मे तत्सर्वं. कृपया आकारान्तः स्त्रीलिङ्गः कृपाशब्दः तृतीया विभक्तिः एकवचनं कथय. कथवाक्यप्रबन्धे धातुः लोट्लकार मध्यमपुरुषः एकवचनं मे. सर्वनाम अस्मत् शब्दः चतुर्थी विभक्तिः एकवचनं तत्. सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं सर्वं. सर्वनाम नपुंसकलिङ्ग सर्वशब्दः द्वितीया विभक्तिः एकवचनं. कृपया वह सब मुझे कहो. कृपा जैसी అదంతా నాకు చెప్పు. प्रथमः कुमारः पश्य एतद् आलेख्यं. पश्य दृशिर्प्रेक्षणे धातुः लोट्लकार मध्यमपुरुषः एकवचनं एतत्. सर्वनाम नपुंसकलिङ्ग एतत् शब्दः द्वितीया विभक्तिः एकवचनं आलेख्यम् अकारान्तः नपुंसकलिङ्ग आलेख्य शब्दः द्वितीया विभक्तिः एकवचनं. एतत् विशेषणम् आलेख्यं विशेष्यः. इस चित्र को देखो. ఈ చిత్రాన్ని చూడు. किम इदं किम सर्वनाम नपुंसकलिङ्ग किम शब्दः प्रथमा विभक्तिः एकवचनं इदम् अकारान् सर्वनाम नपुंसकलिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं. यह क्या? इदेमिति. द्वितीयः कुमारः अयं किल मेघः. अयं सर्वनाम पुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं किल अव्ययः मेघः अकारान्तः पुल्लिङ्गः मेघशब्दः प्रथमा विभक्तिः एकवचनं. अयं विशेषणं मेघः विशेष्यः. मेहतीति मेघः. यह मेघ इति मेघमु. प्रथमः कुमारः अथ कीदृशः अस्य वर्णः. अथ अव्ययः कीदृशः अकारान्तः पुल्लिङ्गः कीदृशशब्दः प्रथमा विभक्तिः एकवचनं अस्य सर्वनाम पुल्लिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं वर्णः अकारान्तः पुल्लिङ्गः वर्णशब्दः प्रथमा विभक्तिः एकवचनं. कीदृशः विशेषणं वर्णः विशेष्यः. इसका रंग कैसा. దీని రంగు ఎటువంటిది. ద్వితీయः కుమారः श्यामः.
श्यामः अकारान्तः पुल्लिङ्गः श्यामशब्दः प्रथमा विभक्तिः एकवचनं। काला नलुपु। प्रथमः कुमारः। किं यच्छति मेघः जनेभ्यः। किं सर्वनाम नपुंसकलिङ्ग किं शब्दः द्वितीया विभक्तिः एकवचनं यच्छति। दाणदाणे धातुः लट्लकार प्रथमपुरुषः एकवचनं। मेघः अकारान्तः पुल्लिङ्गः मेघशब्दः प्रथमा विभक्तिः एकवचनं। जनेभ्यः अकारान्तः पुल्लिङ्गः जनशब्दः चतुर्थी विभक्तिः बहुवचनं। मेघ लोगों को क्या देता है। మేఘము జనులకు ఏమిస్తున్నది। ద్వితీయः కుమారः। జలం జలం అకారాంతः నపుంసకలింగ జలశబ్దः ద్వితీయా విభక్తిः ఏకవచనం। జల్ నీటిని। ప్రథమः కుమారः। కిం ఏతత్ किं सर्वनाम नपुंसकलिंग किं शब्दः प्रथमा विभक्तिः एकवचनं। एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। यह क्या इति एमिति। द्वितीयः कुमारः। इदम् इन्द्रस्य धनुः। इदं सर्वनाम नपुंसकलिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं। इन्द्रस्य अकारान्तः पुल्लिङ्गः इन्द्रशब्दः षष्ठी विभक्तिः एकवचनं। धनुः सकारान्तः नपुंसकलिंग धनुष शब्दः प्रथमा विभक्तिः एकवचनं। इदं विशेषणं धनुः विशेष्यः। इंदति इति इंद्रः। यह इंद्र का धनुष। इति इंद्रुनि धनुस्सु। कीदृशी प्रथमः कुमारः। कीदृशी अस्य आकृतिः। कीदृशी ईकारान्तः स्त्रीलिङ्गः कीदृशी शब्दः प्रथमा विभक्तिः एकवचनं। अस्य सर्वनाम पुल्लिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं। आकृतिः इकारान्तः स्त्रीलिङ्गः आकृति शब्दः प्रथमा विभक्तिः एकवचनं। कीदृशी विशेषणम् आकृतिः विशेष्यः। इसका आकार कैसा। दीनि आकारमु एटुवंटिदि। द्वितीयः कुमारः। अर्धवर्तुला अर्धवर्तुला आकारान्तः स्त्रीलिङ्गः अर्धवर्तुला शब्दः प्रथमा विभक्तिः एकवचनं। अर्धं वर्तुलं यस्याः सा अर्धवर्तुला। आधा गोल सगम गुण्ड्रग। प्रथमः कुमारः। कीदृशः अस्य वर्णः। कीदृशः अकारान्तः पुल्लिङ्गः कीदृश शब्दः प्रथमा विभक्तिः एकवचनं। अस्य सर्वनाम पुल्लिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं। वर्णः अकारान्तः पुल्लिङ्गः वर्णशब्दः प्रथमा विभक्तिः एकवचनं। कीदृशः विशेषणं वर्णः विशेष्यः। इसका रंग कैसा। दीनि रंगु एटुवंटिदि। द्वितीयः कुमारः। चित्रितः चित्रितः अकारान्तः पुल्लिङ्गः चित्रित शब्दः प्रथमा विभक्तिः एकवचनं। रंग बिरंगा रंगुरंगुल। बहवः वर्णाः अत्र सन्ति। बहवः उकारान्तः पुल्लिङ्गः बहुशब्दः प्रथमा विभक्तिः बहुवचनं। वर्णाः अकारान्तः पुल्लिङ्गः वर्णशब्दः प्रथमा विभक्तिः बहुवचनं। अत्र अव्ययः सन्ति असभुवि धातुः लट्लकार प्रथमपुरुषः बहुवचनं। बहवः विशेषणं वर्णाः विशेष्यः। इसमें बहुत सारे वर्ण हैं। దీంట్లో చాలా రంగులు ఉన్నాయి। రక్తః పీతః నీలः హరితः కౌసుంభः పాటలः च। नीलः अकारान्तः पुल्लिङ्गः नीलशब्दः प्रथमा विभक्तिः एकवचनं। हरितः अकारान्तः पुल्लिङ्गः हरितशब्दः प्रथमा विभक्तिः एकवचनं। कौसुम्भः अकारान्तः पुल्लिङ्गः कौसुम्भशब्दः प्रथमा विभक्तिः एकवचनं। पाटलः अकारान्तः पुल्लिङ्गः पाटलशब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः। लाल पीला नीला हरा केसरी और गुलाबी। ఎరుపు రంగు పసుపు రంగు నీలి రంగు ఆకుపచ్చని రంగు కేసరి రంగు మరియు గులాబీ రంగు। कथम उद्भवति एतद्धनुः मेघे। कथम अव्ययः उद्भवति उत्पूर्वक भूसत्तायां धातुः लट्लकार प्रथमपुरुषः एकवचनं। एतत् सर्वनाम नपुंसकलिङ्ग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। धनुः सकारान्तः नपुंसकलिङ्ग धनुस् शब्दः प्रथमा विभक्तिः एकवचनं। मेघे
अकारान्तः पुल्लिङ्गः मेघशब्दः सप्तमी विभक्तिः एकवचनम्। एतत् विशेषणं धनुः विशेष्यः। यह धनुष मेघ में कैसे उत्पन्न होता है? ఈ ధనుస్సు మేఘంలో ఏ విధంగా ఉత్పన్నమవుతున్నది? ద్వితీయः కుమారः न जानामि खलु तत् न अव्ययः जानामि ज्या अवबोधने धातुः लट् लकार उत्तमपुरुषः एकवचनं खलु अव्ययः तत् सर्वनाम नपुंसकलिंग तत् शब्दः द्वितीया विभक्तिः एकवचनम्। उसको नहीं जानता हूँ, అది నాకు తెలియదు। प्रथमः कुमारः एतत् सूर्यस्य किरणानां संकीर्णं प्रतिबिम्बं भवति। एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। सूर्यस्य अकारान्तः नपुंसकलिंग सूर्यशब्दः अकारान्तः पुल्लिङ्गः सूर्यशब्दः षष्ठी विभक्तिः एकवचनं। किरणानाम् अकारान्तः पुल्लिङ्गः किरणशब्दः षष्ठी विभक्तिः बहुवचनं। संकीर्णम् अकारान्तः नपुंसकलिंग संकीर्ण शब्दः प्रथमा विभक्तिः एकवचनं। प्रतिबिंबम् अकारान्तः नपुंसकलिंग प्रतिबिंब शब्दः प्रथमा विभक्तिः एकवचनं। भवति भूसत्तायां धातुः लट् लकार प्रथम पुरुषः एकवचनम्। एतत् संकीर्णं विशेषणे प्रतिबिंबं विशेष्यः। यह सूर्य के किरणों का मिश्रित प्रतिबिंब होता है। इति सूर्य किरणाल मिश्रित प्रतिबिंबमु। द्वितीयः कुमारः अहो रुचिरं प्रतिबिंबम् अहो अव्ययः रुचिरम् अकारान्तः नपुंसकलिंग रुचिरशब्दः प्रथमा विभक्तिः एकवचनं। प्रतिबिंबम् अकारान्तः नपुंसकलिंग प्रतिबिंब शब्दः प्रथमा विभक्तिः एकवचनं। रुचिरं विशेषणं प्रतिबिंबं विशेष्यः। ओहो सुंदर प्रतिबिंब ओहो అందమైన ప్రతిబింబము। अहो रम्यम एतद्धनुः अहो अव्ययः रम्यम् अकारान्तः नपुंसकलिंग रम्यशब्दः प्रथमा विभक्तिः एकवचनं। एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। धनुः सकारान्तः नपुंसकलिंग धनुस् शब्दः प्रथमा विभक्तिः एकवचनं। रम्यम् एतत् विशेषणे धनुः विशेष्यः। ओहो यह सुंदर धनुष ओहो ఈ అందమైన ధనుస్సు। प्रथमः कुमारः अन्यच्च पश्य एताः तारकाः। अन्यत् सर्वनाम नपुंसकलिंग अन्यत् शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः। दूसरा भी पश्य दृशिर प्रेक्षणे धातुः लोट् लकार मध्यम पुरुषः एकवचनं। एताः सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः द्वितीया विभक्तिः बहुवचनं। तारकाः आकारान्तः स्त्रीलिंगः तारका शब्दः द्वितीया विभक्तिः बहुवचनं। एताः विशेषणं तारकाः विशेष्यः। इन तारों को देखो ఈ నక్షత్రాలను చూడు। द्वितीयः कुमारः असंख्याः खलु एताः विद्यन्ते। असंख्याः आकारान्तः स्त्रीलिंगः असंख्या शब्दः प्रथमा विभक्तिः बहुवचनं। खलु अव्ययः एताः सर्वनाम स्त्रीलिंग एतत् शब्दः प्रथमा विभक्तिः बहुवचनं। विद्यन्ते विदसत्तायां धातुः लट् लकार प्रथम पुरुषः बहुवचनं। एताः असंख्याः विशेषणे तारकाः विशेष्यः। ये असंख्य हैं ఇవి లెక్కబెట్టలేనంత ఉన్నాయి। प्रथमः कुमारः एतासु कानिचित् नक्षत्राणि अन्ये च सन्ति ग्रहाः। एतासु सर्वनाम स्त्रीलिंग एतत् शब्दः सप्तमी विभक्तिः बहुवचनं। कानिचित् अव्ययः नक्षत्राणि अकारान्तः नपुंसकलिंग नक्षत्र शब्दः प्रथमा विभक्तिः बहुवचनं। अन्ये सर्वनाम नपुंसकलिंग अन्यत् शब्दः
सर्वनाम पुल्लिंग अन्यत् शब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः सन्ति असभुवि धातुः लट्लकार प्रथमपुरुषः बहुवचनं ग्रहाः अकारान्तः पुल्लिङ्गः ग्रहशब्दः प्रथमा विभक्तिः बहुवचनं कानिचित् विशेषणं नक्षत्राणि विशेष्यः अन्ये विशेषणं ग्रहाः विशेष्यः। इनमें कुछ नक्षत्र हैं और दूसरे ग्रह हैं। వీటిలో కొన్ని నక్షత్రాలు మరియు కొన్ని గ్రహాలు। ద్వితీయः కుమారः अपि अस्ति किञ्चित् अन्तरम् एतयोः अपि अव्ययः अस्ति असभुवि धातुः लट्लकार प्रथमपुरुषः एकवचनं किञ्चित् अव्ययः अन्तरम् अकारान्तः नपुंसकलिङ्ग अन्तरशब्दः प्रथमा विभक्तिः एकवचनं एतयोः सर्वनाम पुल्लिंग एतत् शब्दः षष्ठी विभक्तिः द्विवचनं। क्या इन दोनों में कुछ भेद है? ఈ రెండిట్లల్ల ఏమైనా భేదం ఉన్నదా? ప్రథమः కుమారः अथ किम् अथ अव्ययः किम् सर्वनाम नपुंसकलिंग किम शब्दः प्रथमा विभक्तिः एकवचनं। और क्या इंकेमिति नक्षत्रस्य प्रकाशः स्वकीयः नक्षत्रस्य अकारान्तः नपुंसकलिङ्ग नक्षत्रशब्दः षष्ठी विभक्तिः एकवचनं प्रकाशः अकारान्तः पुल्लिङ्गः प्रकाशशब्दः प्रथमा विभक्तिः एकवचनं स्वकीयः अकारान्तः पुल्लिङ्गः स्वकीयशब्दः प्रथमा विभक्तिः एकवचनं स्वकीयः विशेषणं प्रकाशः विशेष्यः स्वस्य अयं स्वकीयः। नक्षत्र का अपना प्रकाश है। नक्षत्रं యొక్క ప్రకాశము తనది। గ్రహస్య తు పరకీయः ప్రకాశः ग्रहस्य अकारान्तः पुल्लिङ्गः ग्रहशब्दः षष्ठी विभक्तिः एकवचनं तु अव्ययः परकीयः अकारान्तः पुल्लिङ्गः परकीयशब्दः प्रथमा विभक्तिः एकवचनं प्रकाशः अकारान्तः पुल्लिङ्गः प्रकाशशब्दः प्रथमा विभक्तिः एकवचनं परकीयः विशेषणं प्रकाशः विशेष्यः। ग्रह का प्रकाश तो दूसरों का है। ग्रहं యొక్క ప్రకాశము ఇతరులది। द्वितीयः कुमारः स्पष्टम् एतत् स्पष्टम् अकारान्तः नपुंसकलिङ्ग स्पष्टशब्दः प्रथमा विभक्तिः एकवचनं एतत् सर्वनाम नपुंसकलिङ्ग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। यह स्पष्ट है इति स्पष्टम्। एतदेव ननु सूर्यचन्द्रयोः अन्तरम् एतत् सर्वनाम नपुंसकलिङ्ग एतत् शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः ननु अव्ययः सूर्यचन्द्रयोः अकारान्तः पुल्लिङ्गः सूर्यचन्द्रशब्दः सप्तमी विभक्तिः द्विवचनम् अन्तरम् अकारान्तः नपुंसकलिङ्ग अन्तरशब्दः प्रथमा विभक्तिः एकवचनम् एतद् विशेषणम् अन्तरं विशेष्यः। सूर्यश्च चन्द्रश्च सूर्यचन्द्रौ तयोः सूर्यचन्द्रयोः। यह है सूर्य और चंद्र में भेद। इदे सूर्य चंद्रुల మధ్య भेदमु। प्रथमः कुमारः कथमेव शोभन्ते एतानि सर्वाणि नक्षत्राणि। प्रथमः कुमारः कथम अव्ययः इव अव्ययः शोभन्ते शुभदीप्तौ धातुः लट्लकार प्रथमपुरुषः बहुवचनम् एतानि सर्वनाम नपुंसकलिङ्ग एतत् शब्दः प्रथमा विभक्तिः बहुवचनं सर्वाणि अकारान्तः नपुंसकलिङ्ग सर्वनाम नपुंसकलिङ्ग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं नक्षत्राणि अकारान्तः नपुंसकलिङ्ग नक्षत्रशब्दः प्रथमा विभक्तिः बहुवचनम् एतानि सर्वाणि विशेषणे नक्षत्राणि विशेष्यः। ये सारे नक्षत्र कैसे शोभित होते हैं? ఇవన్నీ నక్షత్రాలు ఏ విధంగా శోభించుచున్నాయి? द्वितीयः कुमारः आकाशः एव कश्चित् सागरः। आकाशः अकारान्तः पुल्लिङ्गः आकाशशब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः कश्चित् अव्ययः सागरः अकारान्तः पुल्लिङ्गः सागरशब्दः प्रथमा विभक्तिः एकवचनम्। आकाश ही एक सागर है। आकाश में ఒక సాగరము। तत्र एतानि सर्वाणि मौक्तिकानि इव स्फुरन्ति। तत्र अव्ययः एतानि सर्वनाम नपुंसकलिङ्ग एतत् शब्दः प्रथमा विभक्तिः बहुवचनं सर्वाणि
सर्वनाम नपुंसकलिंग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं मौक्तिकानि अकारान्तः नपुंसकलिंग मौक्तिकशब्दः प्रथमा विभक्तिः बहुवचनम् इव अव्ययः स्फुरन्ति स्फुरस्फुरणे धातुः लट्लकार प्रथमपुरुषः बहुवचनम्। एतानि सर्वाणि विशेषणे मौक्तिकानि विशेष्यः। वहाँ ये सब मोतियों के समान प्रकाशित होते हैं। अकड़ इवन्नी ముత్యాల వలె ప్రకాశించుచున్నాయి ప్రకాశిస్తున్నాయి। ప్రథమః కుమారः अथवा सृष्टिः एव काचित् लता अथवा अव्ययः सृष्टिः इकारान्तः स्त्रीलिङ्गः सृष्टिशब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः काचित् अव्ययः लता आकारान्तः स्त्रीलिङ्गः लताशब्दः प्रथमा विभक्तिः एकवचनम्। अथवा सृष्टि ही एक लता है లేదా सृष्टिये ओक लता तस्याः लतायाः एतानि सर्वाणि कुसुमानि इव विकसन्ति। तस्याः सर्वनाम स्त्रीलिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं लतायाः आकारान्तः स्त्रीलिंगः लताशब्दः षष्ठी विभक्तिः एकवचनम् एतानि सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः बहुवचनं सर्वाणि अकारान्तः नपुंसकलिंग सर्वशब्दः सर्वनाम नपुंसकलिंग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं कुसुमानि अकारान्तः नपुंसकलिंग कुसुमशब्दः प्रथमा विभक्तिः बहुवचनम् इव अव्ययः विकसन्ति वे पूर्वक कसगतो धातुः लट्लकार प्रथमपुरुषः बहुवचनम्। तस्याः विशेषणम लतायाः विशेष्यः उस लता की ये सब फूलों के समान विकसित होते हैं। आ लतकु इवन्नी पुव्वुल वले विकसिस्तुन्नायि। द्वितीयः कुमारः अहो चतुरः विश्वस्य कर्ता अहो अव्ययः चतुरः अकारान्तः पुल्लिङ्गः चतुरशब्दः प्रथमा विभक्तिः एकवचनं विश्वस्य अकारान्तः पुल्लिङ्गः विश्वशब्दः षष्ठी विभक्तिः एकवचनं कर्ता ऋकारान्तः पुल्लिङ्गः कर्तृशब्दः प्रथमा विभक्तिः एकवचनम्। ओहो विश्व का कर्ता चतुर है। ओहो विश्वम योग का कर्ता निपुणुडु। अहो रमणीया तस्य सृष्टिः अहो अव्ययः रमणीया आकारान्तः स्त्रीलिङ्गः रमणीया शब्दः प्रथमा विभक्तिः एकवचनं तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं सृष्टिः इकारान्तः स्त्रीलिङ्गः सृष्टिशब्दः प्रथमा विभक्तिः एकवचनं रमणीया विशेषणं सृष्टिः विशेष्यः। ओहो उसकी सृष्टि रमणीय है। ओहो अतनि सृष्टि అందమైనది। तं परमेश्वरं नमामः तं सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं परमेश्वरम् अकारान्तः पुल्लिङ्गः परमेश्वर शब्दः द्वितीया विभक्तिः एकवचनं नमामः णमप्रभवत्वे शब्दे च धातुः लट्लकार उत्तमपुरुषः बहुवचनं तं विशेषणं परमेश्वरं विशेष्यः उस परमेश्वर को नमस्कार करते हैं आ परमेश्वरुण్ణి नमस्करिంచుచున్నాము। इति एकादशः पाठः।